श्रीकृष्णकवचं त्रैलोक्यमङ्गलकवचं श्रीनारद उवाच भगवन् सवधर्मज्ञ कवचं यत् प्रकाशितं त्रैलोक्यमङ्गलं नाम कृपया कथय प्रभो। सनत्कुमार उवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं नारायणेन कथितं कृपया ब्रह्मणे पुरा। ब्रह्मणा कथितं मह्यं परं स्नेहाद्वदामि ते अतिगुह्यतरं तत्त्वं ब्रह्म मन्त्रौघविग्रहं यद्रुत्वा पठन्नात् ब्रह्मा सृष्टिं वितनुते ध्रुवं यद्रुत्वा पठनात् पाति महालक्ष्मीर्जगत्त्रयं पठनाद्वारणात् शम्भुः संहताः सर्वमन्त्रवित् त्रैलोक्यजननी दुर्गा महिषासिदि महासुरान् वरतृप्तान् जगानैव पठनाद् वारणाद्यतः एवमिन्द्रादयः सर्वे सर्वैश्वर्यम् आप्नुयुः। इदं कवचम् अत्यन्तगुप्तं कुत्रापि नो वदेत् शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् शठाय परशिष्याय दत्त्वा मृत्युमाप्नुयात्। त्रैलोक्यमङ्गलस्यास्य कवचस्य प्रजापतिः ऋषिछन्दश्च गायत्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु नमो नारायणाय च फालं मे नेत्रयुगलमष्टार्णो भुक्तिमुक्तिदः क्लीं पायाच्छोत्रयुग्मं चैकाक्षर सर्वमोहनः क्लीं कृष्णाय सदा ज्ञानं गोविन्दायेति जिह्निकां गोपीजनपदवल्लभाय स्वाहाननं मम अष्टादशाक्षरो मन्त्रः कण्ठं पातु दशाक्षरः गोपीजनपदवल्लभाय स्वाहा भुजद्वयं क्लीं ग्लौं क्लीं श्यामलाङ्गाय नमः स्कन्दौ रक्षाक्षरः क्लीं कृष्णः क्लीं करोपायात् क्लीं कृष्णाय गतोऽवतु हृदयं भुवनेशानः क्लीं कृष्णः क्लीं स्तनो मम गोपालायाग्रिजायातं कृच्छियुग्मं सदावतु क्लीं कृष्णाय सदा पातु पार्श्वयुग्ममनुत्तमः कृष्णगोविन्दको पातु स्मराद्यौ जयितौ मनुः अष्टाक्षरः पातु नाभिं कृष्णेति द्वक्षरोऽवतु पृष्ठं क्लीं कृष्णकं गल्ल क्लीं कृष्णाय धीरान्तकः शक्तिनी सततं पातु श्रीं ह्रीं क्लीं कृष्णटद्वयम् ऊरु सप्ताक्षरं पायात् त्रयोदशाक्षरोऽवतु श्रीं ह्रीं क्लीं पदतो गोपीजनवल्लभपदं ततः श्रिया स्वाहेति पायु वै क्लीं ह्रीं श्रीं सदशार्णकः जानुनी च सदा पातु क्लीं ह्रीं श्रीं च दशाक्षरः त्रयोदशाक्षरः पातु जङ्गे चक्राद्युदायुधः अष्टादशाक्षरो ह्रीं श्रीं पूर्वको विंशदर्णकः सर्वाङ्गं मे सदा पातु द्वारकानायको बली नमो भगवते पश्चाद्वासुदेवाय तत्परं धाराद्यो द्वादशार्णोऽयं प्राच्यां मां सर्वदावतु श्रीं ह्रीं क्लीं च दशनार्नस्तु क्लीं ह्रीं श्रीं षोडशार्णकः गदाद्युदायुधो विष्णुर्मामग्रेर्दिशि रक्षतु ह्रीं श्रीं दशाक्षरो मन्त्रो दक्षिणे मां सदावतु तारो नमो भगवते रुक्मिणीवल्लभाय च स्वाहेति षोडशार्णोऽयं नैऋत्यां दिशि रक्षतु क्लीं ऋषिकेशवंशाय नमो मां वारुणोऽवतु अष्टदशार्णः कामान्तो वायव्ये मां सदावतु श्रीमायाकामतृष्णाय गोविन्दाय द्विको मनः द्वादशार्णात्मको विष्णुरुत्तरे मां सदावतु वाग्भवं कामकृष्णाय ह्रीं गोविन्दाय तत्परं श्रीगोपीजनवल्लभाय स्वाहा हस्तौ ततः परं द्वाविंशत्यक्षरो मन्त्रो मामेशाने सदावतु कालीयस्य फणामध्ये दिव्यं नृत्यं करोति तं नमामि देवकी पुत्रं नृत्यराजानमच्युतं द्वात्रिंशदक्षरो मन्त्रोऽप्यदो मां सर्वदावतु कामदेवाय विद्महे पुष्पबाणाय धीमहि तन्नो नङ्गः प्रचोदयादेश मां पातुर्जोर्ध्वतः इति ते कथितं विप्र ब्रह्ममन्त्रोगविग्रहं त्रैलोक्यमङ्गलं नाम कवचं ब्रह्मरूपकं ब्रह्मणा कथितं पूर्वं नारायणं
मुखाच्युतं तव स्नेहान् मया ज्ञातं प्रवप्यं न कस्यचित् गुरुन् प्रणम्य विधिवत् कवचं प्रपठेत् ततः सुकृद्स्वीर्यज्ञानं स हि सर्वतोपोमयः मन्त्रेषु सकलेष्वेव देशिको नात्र संशयः शतमष्टोत्तरं चास्य पुरश्चर्याविधि स्मृतः हवनादीं दशांशेन कृत्वा तत्साद ये ध्रुवं यदि स्यात् सिद्धकवचो विष्णुरेव भवेत् स्वयं मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्याविधानतः स्पर्धामुद्भूय सततं लक्ष्मीर्वाणी वसेत् ततः पुष्पाञ्जलष्टकं दत्त्वा मूलेनैव पठेत् सकृत् दशवर्षसहस्राणि पूजायाः फलमाप्नुयात् भूर्जे विलिख्य गुलिकां स्वर्णस्तां धारयेद्यदि कण्ठे वा दक्षिणे वा बाहो सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि भाजप्रेयशतानि च महादानानि यान्येव प्रादक्षिण्यं भुवस्तथा कलां नार्हन्ति तान्येव सकृदुच्चारणात् ततः कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः त्रैलोकां क्षोभयत्येव त्रैलोक्यविजयी स हि इदं कवचमज्ञात्वा यचेद्यः पुरुषोत्तमं शतलक्षप्रज आप्नोति न मन्त्रस्यस्य सिद्ध्यति इति श्रीनारदपाञ्चरत्ने ज्ञानामृतसारे त्रैलोक्यमङ्गलकवचम्।